आदिकवि भानुभक्त आचार्यः कश्चित् ऐतिहासिकः पुरुषः न, अपि तु सः समग्र नेपाली भाषायाः संस्कृतेः अस्मितायाश्च प्राणः अस्ति। यदा अस्माकं समाजे संस्कृतस्य काठिन्यं दृष्ट्वा जनाः संस्कृतज्ञानतः दूरे तिष्ठन्ति स्म, तदा भानुभक्तेन क्रान्तिकारी कार्यं कृतं। भानुभक्तस्य जीवनक्रमः अतीव सरलः अस्ति, अपि तु सन्देशमूलकः अपि अस्ति। 1780 विक्रमसंवत्सरे आषाढशुक्लद्वितीयायां तनहुमण्डलस्य रामघाग्रामे तस्य जन्मः अभवत्। भानुभक्तस्य प्रेरणास्रोतः एकः सामान्यघासी तृणच्छेदकः आसीत्। एकः तृणच्छेदकस्य इच्छया, कूपखननस्य इच्छया भानुभक्तस्य एतां भावनां जागृतवान् यत् मरणोत्तरं लोके कीर्तिः स्थातव्या। एतस्मात् कारणेन भानुभक्तेन स्वजीवनं नेपाली भाषायाः कृते समर्पितवान्। भानुभक्तस्य महत्तमं योगदानं तु रामायणस्य नेपाली भाषायाम् अनुवादः अस्ति। तेन आध्यात्मिकं ज्ञानं, मर्यादा पुरुषोत्तम रामस्य च आदर्शः सर्वसामान्यानां गृहे गृहे प्रापितः। तेन केवलं काव्यं न रचितम्, अपि तु विविधासु उपभाषासु विभक्तान् जनान् एकसूत्रं बद्धुं भाषायाः एकता स्थापिता। वधूशिक्षा, भक्तमाला, प्रश्नोत्तरी च भानुभक्तस्य प्रमुखाः कृतयः सन्ति। अतः अस्माकं नेपाली समाजे, अस्माकं नेपाली जनानां कृते भानुभक्तस्य महत्त्वं निरतिशयम् अस्ति। यदि वयं नेपाली भाषया विश्वपटले स्वस्य अभिज्ञानं रक्षामः चेत् एतस्य कारणं भानुभक्त आचार्यम् एव अस्ति। अतः वयं सर्वे अपि भानुभक्तेन एतं शिक्षाम् अनुगृहीत्वा भानुभक्तस्य मार्गे अनुसृत्य चलामः चेत् स्वस्य भाषायाः अभिवर्धनं भविष्यति। भानुभक्तस्य जयन्त्याः अपि सम्यक् रूपेण आचरणं भविष्यति इति उक्त्वा अधुना अहं विरमामि। नमो नमः।